अत्यन्तश्चरतिरोचना व्याख्यान्महिषस्सुवः यत्वा क्रोद्धपरो वपमन्यो यदवर्त्या सुकल्पमग्ने तव पुनस्तोद्दीपयामसे यत्ते मन्यपरो तस्य पृथिवी मनोदध्वसे आदित्या विश्वेदग्देवा वसवश्च समाभरन् मेदिने देवी वसुन्धरा स्यात् वसुधा देवी वासवी ब्रह्मवर्चस पितॄणाम् श्रोत्रं चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसोदरी सदने सत्यायने सेता समुद्रवते सावित्रे हनो देवी मह्यगे महोधरणे महोऽप्यधिष्ठा शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणे इन्द्रपत्ने व्यापिने सुरसित इह वायुमते जलशये श्रेयं धाराय सत्यन्दो परिमेदिने स्वारिणय विष्णुपत्ने महे देवी माधवी माधवप्रिया लक्ष्मी प्रियसखे देवी नमाम्यच्युतवल्लभा धनुर्धरायै विद्महे सर्वसिद्धे च धीमहि तन्नो धरः प्रचोदयात् धनुर्धरायै विद्महे सर्वसिद्धे च धीमहि तन्नो धरः प्रचोदयात् समुद्यासकं शुश्रूषेऽन्याम् मनुष्येभ्यस्तं देवा अवन्तु शोभाजैर्विचरोऽनुवदन्तु ॐ शान्ति शान्ति शान्तिः तत्संयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवे स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजम् तन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्ति शान्ति शान्तिः सन्नो वादः पवताम् मातरिश्वासन्नस्तपतु सूर्यः अहने
सम्भवन्तु नः शकुरात्रिः प्रतिधीयता समुषाणो यच्छतु समादित्य उदेतु नः शिवा नश्यन्तमा भव सुमृडीका सरस्वती मादेव्योमसन्दृशे क्रीडायैवास्त्वमध्वास्त्वमन्तो भूय स्ममावास्त्वच्छित्स्मक्यवास्त्वस्य भूयात् योऽस्मान् द्वेष्टियम् च वयम् विस्मः प्रतिष्ठासि प्रतिष्ठावन्तो भूयास्मम प्रतिष्ठायाच्छित्स्मक्य प्रतिष्ठस्य भूयाद्योऽस्मान् द्वेष्टियम् च वयम् द्वेष्मः आवातवाहि भेषजम् विवातवाहि यद्रपः त्वगं हि विश्वभेषजो देवानां दोदयीयसे वाविमौ वातौ वात आसिन्धोरापरावतः लक्ष्यं मे अन्य आवातु परा न्यो वातु यद्रवः यदत वातते गृहे मृतस्य निधिरिहितः ततो नो देहि जीवसे ततो नो देहि भेषजम् ततो न मह आवह वात आवातु भेषजम् शम्भोर्मयो भोर्नो हृदे प्रणयोगं शीतारिषते इन्द्रस्य गृहसितं त्वा प्रपद्ये सुगुष्या स्वाहा सहयन्मे अस्ति तेन भुः प्रपद्ये भुवः प्रपद्ये सुवः प्रपद्ये भुवः सुवः प्रपद्ये वायुं प्रपद्ये देवतां प्रपद्ये स्मारमखणं प्रपद्ये प्रजापते ब्रह्मकोशं ब्रह्म प्रपद्य प्रपद्ये अन्तरिक्षम् उर्वन्तरं बृहदग्नयः पर्वता स्वस्त्या स्वस्तिमान्तया स्वस्त्या स्वस्ति मानसानि प्राणापानौ मृत्युर्मापातं प्राणापानौ मामाहासिष्ठं मयि मेधा मयि प्रजा मयि अग्निस्तेजो दधातु मयि मेधा मयि प्रजा मयीन्द्र इन्द्रियं दधातु मयि मेधा मयि प्रजा मयि सूर्यो भ्राजो दधातु युभिरक्तुभिः परिपातमस्मानरिष्टेभिरस्विन सौभगेभिः तन्नो मित्रो वरुणो मामहन्तामदितिः सिन्धु पृथिवी उत द्यौः कयानश्चित्रा भुवदोति सदा वृधः सखा कया सचिष्ठया वृता स्वा सत्यो मदाना मगं हिष्टो मत्सदन्धसः दृढा
वाचिदारुजे वसु अभीषु नः सखीनामविता जरितॄणा शतं भवास्योतिभिः वयः सुपर्णा उपसेदुरिन्द्रम् प्रियमेधा ऋषयो नाधमानाः अपध्वान्तवर्नुहि पुर्धिचक्षुर्मध्यस्मान् निधयेव बद्धान् सन्नो देवीरभीष्टय आपो भवन्तु पीतये संयोरभिस्रवन्तु नः ईशानावार्याणाम् क्षयन्तेश्चर्षणीनाम् अपयाचामि भेषज सुमित्राण आप ओषधयः सन्तु दुर्मित्रास्तस्मै भूयासुर्योऽस्मान् द्वेष्टियम् च भयम् द्वेष्मः आपोहिष्ठामयो भुवस्तानपूर्जेदधातना महेन्द्रनाय रक्षसे यो वः शिवतमोरसस्तस्य भाजयते हनः औषधीरिव मातरः शान्तिः शान्तिरेव शान्तिः शान्तिर्मे व्याख्यास्यामः वर्णस्वरः मात्राबलम् सामसन्तानः इत्युक्तस्येक्षाध्यायः सहनौ यशः सहनौ ब्रह्मवर्चसा अथातः संहिताया उपनिषदं व्याख्यास्यामः पञ्चस्वधिकरणेषु अधिलोकमधिज्योतिषमधिवेद्यमधिप्रजमध्यात्मा कामः संहिता इत्याचक्षते अथाधिलोकम् पृथिवी पूर्वरूपम् यौरुत्तररूपम् आकाशसन्धिः वायुसन्धानम् इत्यधिलोकम् अथाधिज्योतिषम् अग्निः पूर्वरूपम् आदित्य उत्तररूपम् आपस्सन्धिः वैद्युतसन्धानम् इत्यधिज्योतिषम् अथाधिविद्या आचार्य पूर्वरूपम् अन्ते वास्युत्तररूपम् विद्यासन्धिः प्रवचनगुंसन्धानम् इत्यधिविद्या अथाधिप्रजा माता पूर्वरूपम् पितोत्तररूपम् प्रजासन्धिः प्रजननगुंसन्धानम् इत्यधिप्रजा अथाध्यात्मा अधराहणु पूर्वरूपम् उत्तराहणुरुत्तररूपम् वाक्सन्धिः जिह्वासन्धानम् इत्यध्यात्मा इति मामहासंहिताः य एवमेतामः संहिता व्याख्याता वेद सन्धीयते प्रजया पशुभिः ब्रह्मवर्चसेनान्नाद्येन सुवर्गेण लोकेन यश्छन्दसा वृषभो विश्वरूपः छन्दोभ्योऽध्यमृतात्
सम्बभूव समेन्द्रो मेधया स्पृणोतु अमृतस्य देवधारणो भूयास शरीरं मे विचर्षण जिह्वा मे मधुमत्तमा कर्णाभ्यां भूरिविश्रुवम् ब्रह्मणः शशि मेधया पिहितः श्रुतं मे गोपाय आवहन्ति वितन्वाना पर्वणा चिरमात्मनः वासागं मम गावश्च अन्नपाने च सर्वदा ततो मे सृजमावह तामसां वसुभिः सह स्वाहा आमायन्तु ब्रह्मचारिणः स्वाहा यतो जने सानि स्वाहा श्रेयानवश्च ससानि स्वाहा अन्त्वा भग प्रविशानि स्वाहा समा भग प्रविश स्वाहा अस्मिन् सहस्रशाखे विभगाहन्द्वजिमृजे स्वाहा यथा प्रवतायन्ति यथा मासा अहर्जर एवं मां ब्रह्मचारिणः धातरायन्तु सर्वतः स्वाहा प्रतिवेशसि प्रमाभाहे प्रमापद्यस्व भूर्भुवस्व वरिति वा एतास्तिस्रो व्याहृतयः आसामुहस्मै तां चतुर्थी माहाचमस्यः प्रवेदजते मह इति तद्ब्रह्मा स आत्मा अन्या देवता घोरिति वा अयं लोकः भुव इत्यन्तरिक्षम् स्ववरेत्यसौ लोकः मह इत्यादित्यः आदित्येन वाव सर्वे लोका महीयन्ते भूरिति वा अग्निः भुव इति वायुः भुवरित्यादित्यः मह इति चन्द्रमाः चन्द्रमसा वाव सर्वाणि ज्योतिगुंषि महीयन्ते घोरिति वार्चः भुव इति सामानि स्ववरिति यजोगंषि मह इति ब्रह्मा ब्रह्मणा वाव सर्वे वेदा महीयन्ते भूरिति वै प्राणः भव इत्यपानः भुवरिति व्यानः मह इत्यन्नम् अन्नेन वाव सर्वे प्राणामहीयन्ते पावायेताश्चतस्रश्चतुर्धा चतस्रश्चतस्रो व्याहृतयः कायो वेद स वेद ब्रह्मा सर्वेऽस्मै देवा बलिमावहन्ति य एषन्तर्हृतय आकाशः तस्मिन्नयं पुरुषो मनोमयः अमृत हिरण्मयः अन्तरेण तालुके य एष स्तन इवावलम्बते सेन्द्रयोनिः यत्रासौ केशान्तो विवर्तते व्यपक्यशीर्षकपाले भूरित्यग्नौ प्रतितिष्ठति भव इति वायौ सुभरित्यादित्ये मह इति ब्रह्मणि आप्नोति स्वराज्यम् आप्नोति मनसस्पतिम्
श्रोत्रपतिश्चक्षुष्पतिः श्रोत्रपतिर्विज्ञानपतिः एतत्ततो भवति आकाशशरीरं ब्रह्मा सत्यात्मप्राणारामं मन आनन्द शान्तिसमृद्धममृतम् इति प्राचीनयोग्योपास्वा पृथिव्यन्तरिक्षं ज्योर्दिशो वान्तरदिशाः अग्निर्वायुरादित्यश्चन्द्रमा नक्षत्राणि आप ओषधयो वनस्पतय आकाश आत्मा इत्यधिभूतम् अथाध्यात्मा प्राणो व्यानपान उदानः समानः चक्षुश्रोत्रं मनोवाक्त्वके कर्ममागुंसग्स्रवास्थिमज्जा एतदधिविधाय ऋषिरवोचते पाङ्क्तं वा इदगं सर्वम् पाङ्क्तेनैव पाङ्क्तज्ञस्पृणोति ओमिति ब्रह्मा ओमितीदकं सर्वम् ओमित्येतदनुकृतिः स्म वा अप्योश्रावयेत्याश्रावयन्ति ओमिति सामानि गायन्ति वगंसमिति शस्त्राणि सकंसन्ति ओमित्यध्वर्यो प्रतिकरं प्रतिगृह्णाति ओमिति ब्रह्मा प्रसौति ओमित्यग्निहोत्रमनुजानाति ओमिति ब्राह्मणः प्रवक्ष्यन्नाह ब्रह्मोपाप्नवानीति ब्रह्मैवोपाप्नोति कृतन्तस्वाध्याय प्रवचने च सत्यं च स्वाध्याय प्रवचने च तपश्च स्वाध्याय प्रवचने च तमश्च स्वाध्याय प्रवचने च समश्च स्वाध्याय प्रवचने च अग्नयश्च स्वाध्याय प्रवचने च अग्निहोत्रं च स्वाध्याय प्रवचने च अतिथयश्च स्वाध्याय प्रवचने च मानुषं च स्वाध्याय प्रवचने च प्रजा च स्वाध्याय प्रवचने च प्रजनश्च स्वाध्याय प्रवचने च प्रजातिश्च स्वाध्याय प्रवचने च सत्यमिति सत्यवचाराधीतरः अपैदितवो नित्यः पौरुषेष्टिः स्वाध्याय प्रवचने एवेति नाको मौद्गल्यः तद्धि तपस्तद्धि तपः अहं वृक्षशरेरिव कीर्तिः पृष्ठं गिरेरिव भवपित्रो वाजिनीव स्ववृतमस्मि रविनगं सवर्चसम् सुमेधा अमृतक्षितः इति त्रिसङ्गोर्वेदानुवचनम् वेदमनुच्याचार्योऽन्ते वासिनमनुशास्ति सत्यं वद धर्मं चरा आध्यायान्मा प्रमादः आचार्याय प्रिगन्धनमाहृत्य प्रजातन्तुं मा व्यवच्छे
श्रीः सत्यान्न प्रमदितव्यम् धर्मान्न प्रमथितव्यम् कुशलान्न प्रमदितव्यम् धूर्त्यैन प्रमथितव्यम् स्वाध्याय प्रवचनाभ्याम् न प्रमदितव्यम् देवपितृकार्याभ्यान्न प्रमथितव्यम् मातृदेवो भव पितृदेवो भव आचार्यदेवो भव अतिथिदेवो भव यान्यनवद्यानि कर्माणि तानि सेवितव्यानि नो इतराणि यान्यस्माकं सुचरितानि तानि त्वयोपास्यानि न इतराणि एके च स्मच्छ्रेयागंसो ब्राह्मणाः तेषां त्वयासनेन प्रश्वसितव्यम् श्रद्धया देयम् अश्रद्धया देयम् श्रिया देयम् ह्रिया देयम् भिया देयम् संविदा देयम् अथ यदि ते कर्म विचिकित्सा वा वृत्तविचिकित्सा वा स्यात् एतत्र ब्राह्मणाः सम्मर्षिणाः युक्ताः अलक्षाधर्मकामास्युः यथा ते तत्र वर्तेरन् तथा तत्र वर्तेथाः तथाभ्याख्यातेषु एतत्र ब्राह्मणाः सम्मर्षिणाः युक्ताः अलक्षाधर्मकामास्युः यथा ते तेषु वर्तेरन् तथा तेषु वर्तेथाः एष आदेशः एष उपदेशः एष वेदोपनिषत् एतदनुशासनम् एवमुपासितव्यम् एवमुचैतदुपास्य सन्नो मित्रः संवरुणः तन्नो भवत्वर्यमा सन्न इन्द्रो बृहस्पतिः तन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वामेव प्रत्यक्षं ब्रह्मावादिश ऋतमवादिश सत्यमवादिश तन्मामावीत् तद्वक्तारमावीत् आवीन्मा आवीद्वक्तारम् ॐ शान्ति शान्ति शान्तिः सहनाववतु सह नौ भुनक्तु सह वीर्यङ्करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः ब्रह्मविदाप्नोति परम् तदेशाभ्युक्ता सत्यं ज्ञानमनन्तं ब्रह्म यो वेद निहितं गुहायां परमे व्योमन् सोऽश्नुते सर्वान् कामान् सः ब्रह्मणा विपश्चितेति तस्मात् वा एतस्मादात्मन आकाशः सम्भूतः आकाशाद्वायुः वायोरग्निः अग्नेरापः अद्भ्यः पृथिवी पृथिव्या ओषधयः ओषधेभ्यो अन्नात्
పురుషః సవా ఏష పురుషో నరసమయః తస్యేదమేవ శిరః అయం దక్షిణః పక్షః అయముత్తరః పక్షః అయమాత్మా ఇదం పుచ్చం ప్రతిష్ఠా తదప్యేష శ్లోకో భవతి. కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా గంధము పూసే వేలి కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా అద్దము చూచే వేలే అప్పటప్పటికి అద్దము నీ మోము కంటే అపురూపమా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా ఒత్తిక తామర విరిని ఒత్తేవు కన్నులా దగ్గరి కన్నుల కంటే కమలము ఘనమా గద్దరి కన్నుల కంటే కమలము ఘనమా గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా బంగారు వెట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా బంగారు వెట్టే వేలే పడతి నీ మేనింద బంగారు నీ తను కాంతి ప్రతి వచ్చినా ఉంగరాలేటికి నీ ఒడికప్పు వేళ ఉంగరాలేటికి నీ ఒడికప్పు వేళ పెంగళి మణులోని వేలిగోర బోలున పెంగళి మణులోని వేలిగోర బోలున గంధము పూసే వేలే కమ్మని మేనా ఈ గంధము నీ మేని తావి కంటే నెక్కుడా
ॐ